आप्याय स्वसमेत देह विश्वदस्वमरुष्ण्यं आप्याय स्वसमेत देह विश्वदस्वमरुष्ण्यं भवां वाजस्य संगरे श्रीवल्ली देवसेना समेता सुब्रह्मण्येश्वर स्वामी नमः क्षीरेणास्नपय्यामि नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनेसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मे परोगुंसित मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मत्त मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वस्म्या च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे तुषिश्च मे नमो सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः या इषवो यातु दानानां ये वा वनस्पतीननु ये वा वटेषु सेरते तेभ्यः सर्पेभ्यो नमः इदगं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषां मनयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवी मनुष्यं चरन्ति येषां माश्रेषा अनुयन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि निगृह्वैरसमायुतैः कालैर्हरित्यमापन्नैः इन्द्रायाहि सहस्रयुगो अग्निर्विभ्राड्यवदनः वायुष्ये अधिकदृगः संवत्सरो मिगावरुणैः नित्यात्रेऽनुजनात्तमां सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यो श्रीवल्ली देवसेना समेत सुब्रह्मण्येश्वर स्वामी नमः।